करारविन्दे न पदारविन्दम् मुखारविन्दे विनिवेशयन्तम् वटस्य पत्रस्य पुटेशयानम् बालं मुकुन्दं मनसा स्मरामि श्रीकृष्णगोविन्द हरे मुरारे हे नाथ नारायणवासुदेव जिह्वे पिबश्वामृतमेतदेव गोविन्द दामोदर्माद्वेति गोविन्द गोपकन्या विक्रेतुकामाखिलगोपकन्या मुरारिपादार्पितचितवृत्ति दद्यादिकं मो हवसाध्वोच गोविन्द मोति गोविंद दामो दर्माद्वेति गृहे दर्माद गृहे गोपवधूकदम्बा सर्वे मिलित्वा समवाप्ययोगम् पुण्यानि नामानि पठन्ति नित्यम् गोविन्दवेति गोविन्द दामोदर् माद्वेति गो सुखं दामो सयाना निलये निजेपी नामानि विष्णो प्रवदन्ति मर्त्या ते निश्चितं तन्मयतां व्रजन्ति गोविन्दवेति गोविन्द दामो धर्मादवेति जिहवे सदेवं भजसुन्दराणि नामानि कृष्णस्य मनोहराणि समस्तभक्तार्तिविनाशनानि गोविन्द दामोदर्माधवेति सुखावसाने इदमेव सारम् दुःखावसाने इदमेव ज्ञेयम् देहावसाने इदमेव जाप्यम् गोविन्द दामो गोविन्द दामोदर्माद्वेति जिह्वेरसज्ञे मधुरप्रियात्वं सत्यं हितं त्वं परमं वदामि आवर्णयेथा मधुराक्षराणी गोविन्द दामोति गोविन्द दामो दर्माद्वेतिमेव दर्माद याचे मम देहि जिह्ववे समागते दण्डधरे कृतान्ते वक्तव्यमेवं मधुरं शुभक्त्या गोविन्द गोविन्द दामो, गोविन्द दामो राधा वर्गो श्रीकृष्णराधार्गोकुलेश गोपालगोवर्धननाथ विष्णो जिह्वेपि वश्वामृतमेत देव गोविन्द दामोति गोविन्द दामो दर्माद्वेति गो गोविन्द दामो धर्माद्वेदी